उपयातानां सुदृशां कुसुमायुधबाणपातविवशानाम् अभिवाञ्छितं विधातुं कृतमतिरपिता जगात वाममिव। गगनगतं मुनिनिवहं श्रावयितुं जगितकुलवधूधर्मं धर्म्यं खलु ते वचनं कर्म तु नो निर्मलस्य विश्वास्यम्। आकर्ण्यते प्रतीपां वाणीं येणीदृशः परन्दीनाः मामा करुणासिन्धो परित्यजेति अतिचिरं विलेपुस्ताः। तासां रुदितैर्लभितैः करुणाकुलमानसो मुरारे त्वं ताभिः समं प्रवृत्तो यमुनापुलिनेषु काममभिरन्तुं। चन्द्रकरस्यन्दलसत् सुन्दरयमुनातटान्तवीथीषु गोपीजनोत्तरीयैः आपादितः संस्तरोण्यशीदस्त्वं। सुमधुरनर्मालपनैः करसङ्ग्रहणैश्च चुम्बनोल्लासैः गाढालिङ्गनसङ्गैः त्वम् अङ्गनालोकम् आकुलीचकृषे। वासोहरणदिने यद्वासोहरणं प्रतिश्रुतं तासा तदपि विभोरसविवशस्वान्तानां कान्तशुभ्रुवामददाः। गन्धलितघर्मलेशं कुन्दमृदुस्मेरवक्त्रपाथोजं नन्दसुदत्वां त्रिजगत्सुन्दरम् उपगूह्य नन्दिता बालाः। विरहेष्वङ्गारमयः शृङ्गारमयश्च सङ्गमे हि त्वं नितराम् अङ्गारमयः तत्र पुनः सङ्गमेऽपि चित्रमिदम्। राधातुङ्गपयोधर साधु परिरम्भ लोलुपात्मानम् आराधये भवन्तं पवनपुराधीश शमय सकलगदान्। आराधये भवन्तं पवनपुराधीश शमय सकलगदान्। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।